ராதே கிருஷ்ணா ஓம் ஸ்ரீ மகாபிரிவா சரணம் நமஸ்காரம் ஸ்ரீ மூக்க பஞ்ச சதியில் பாதார விந்த சதகம் படிச்சுன்னு வந்துட்டுருக்கேன் இதுவரையிலும் ஐம்பது ஸ்லோகங்கள் படிச்சிருக்கேன் இன்னைக்கு ஐம்பத்தி ஓராவது ஸ்லோகத்திலேருந்து படிக்கலான் இருக்கேன் ஓம் ஸ்ரீ காமாட்சி தேவியே துணை அபிஸ்ராந்தம் திஷ்டவ कन्दरपुटी कुटीरान्तप्रौठं नखरुचिसटालीं प्रकटय प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसां तमो वेतण्डेन्द्रम् तव चरणकण्टीरवपतिः पुरस्तात् कामाक्षी प्रचुरसमाखण्टलपुरी पुरन्ध्रीनाम्लास्यम् तव ललितमालोक्य शनकैः नखस्वीभिस्मेरा बहुवितनुतेनूपुरवैः समर्कृत्या शङ्के चरणयुगली चाटुरचनाः चमत्कृत्याशंके, चरणयुगली चाटुरचनाः सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मुकुटशिरेखा हिमजलैः स्फुरन्ती कामाक्षी स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्री पथिकसुदृशा पादयुगली नतानां सम्पत्तेः अणवरतमाकर्षणजपः प्ररोहत् संसार प्रसरगरिमस्तम्भन जपः स्मरहरमनो मोहनजपः पटियानः पदनलिनमञ्जीर पदनलिनमञ्जीरनिनदः वितन्विधानाथे मम शिरसि कामाक्षि कृपया पदाभोजन्यासं भोजन्यासं पशुपरिभृटप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसर तृषाणानन्द्यन्ते नलिनभवनारायणमुखाः ना प्रणामोऽद्यन्दारकमुकुटमन्दारकलिका विलोलल्लोलम्भ प्रकरमय धूमः प्रचुरिमा प्रदीप्तः पादाब्ज द्युतिविततिपाटल्यलहरी कृशानुकामाक्ष्यां मम दहतु संसार विपिनौ वल्श्रीक्षाधिप शिशुसतृक्षवनक जिघ्रक्षु तरसुहक्षुक क्षण कामाक्षी क्षपित पव संक्षोपक्रिमा वचो वै चक्षण्यं चरणयुगली पक्ष्मलयतात् समन्तात् कामाक्षी क्षततिमिरसन्तान् सुभगान् अनन्ताभिर्भाभिः दिगन्तान् विरचयन् अहन्तायाहन्ता हन्तात् मम जटिमतन्तावलहरी विभिन्तां सन्तापं तव चरणचिन्तामणिरसो दधानो भास्वताम् अमृतनिलयो लोहितवपु विनम्राणां सौम्यः गुरुरपि कवित्वं च कलय गतौ मन्दो गङ्गाधर महिषि कामाक्षि भजता तमः तव चरणपद्मो विजयते नयन्ती दासत्वं नलिनभवमुख्यान् असुलभ प्रदनादीनामरतरुदौभाख्य जननी जगज्जन्म क्षेम क्षय विधिषु काम पदों कह तव भनितु माहो புருஷ அறுபது வரையிலும் படிச்சிருக்கேன் இன்னைக்கு எல்லாரும் ஆத்தில் படித்து பாருங்க ஓம் ஸ்ரீ காமாட்சி தேவியே துணை ராதே கிருஷ்ண ஓம் ஸ்ரீ சரணம் நமஸ்காரம்